अभिवादने अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकसभा निर्वाचनस्य द्वितीयचरणपरा सन्नद्धता अन्तिमे क्रमे 13 राज्यसम्बद्धानाम् अथ केन्द्रशासितप्रदेशानां च 88 आसनेषु भवेत् श्वः मतदानानुष्ठानम्। तृतीयचरणगत निर्वाचनाय सर्वाणि दलानि स्वस्वसामर्थ्यं प्रदर्श्यमानानि। प्रधानमन्त्री नरेन्द्र मोदी सम्बोधयेत् अद्य उत्तरप्रदेश मध्यप्रदेशयोः अनारतम् आयोज्यमानाः जनसभाः। अमितशाह तेलंगाना ओडिशा इत्येतयोः राज्ययोः अथ राजनाथ सिंहः उत्तरप्रदेशे संलग्नौ स्यातां निर्वाचनप्रचारकार्ये। चतुर्थचरणार्थं नामाङ्कनपत्रप्रपूरणस्य अद्य अन्तिमं दिनं। सपा इत्येतद्दलीयः प्रमुखः अखिलेश यादवः कन्नौजतः नामाङ्कनं स्वकीयं प्रपूरयेत्। आन्ध्रप्रदेशविधानसभा निर्वाचनार्थमपि तावत् नामाङ्कनपत्रप्रपूरणस्य अद्य एव अन्तिमं दिनम्। अन्ताराष्ट्रीयवार्तासु केन्यादेशे अतिवृष्ट्या जलप्लवेन च जनजीवनं सन्त्रस्तम्। केन्या रेड क्रॉस सोसाइटी इत्येतस्याः संस्थायाः अनुसारेण साम्प्रतं यावत् 38 जनानां मृत्युः अथ 11 सहस्राधिकनागरिकाणां तत्रत्यानां विस्थापनं जातमस्ति। अथ क्रीडावार्तासु IPL इत्येतस्यां प्रथित क्रिकेट प्रतियोगितायाम् अद्य हैदराबाद बेंगलुरु दलयोः मध्ये भवेत् संघट्टः। ह्यः क्रीडिते द्वन्द्वे तावत् डेल्ही कैपिटल्स इत्येतेन दलेन गुजरात टाइटन्स इत्येतत् दलं 4 धावनाङ्कैः पराजितम्। ऋषभपन्तस्य अत्र स्पर्धायां विशेषप्रदर्शनम्। साम्प्रतं वार्ताः विस्तरेण। निर्वाचनकालावधौ राजनीतिकदलानि जवीयस्या गत्या प्रचारे सन्ति संलग्नानि। अत्र क्रमे भाजपेति दलपक्षतः अनुक्रमं प्रचाराभियानं प्रवर्तमानमस्ति। भाजपेति दलस्य वरिष्ठः प्रचारकः प्रधानमन्त्री नरेन्द्र मोदी च अद्य उत्तरप्रदेश मध्यप्रदेश राज्ययोः जनसभाः कुर्यात्। ध्येयास्पदम् एतत् यत् प्रधानमन्त्री नरेन्द्र मोदी प्रथमं तावत् मध्यप्रदेशस्य मुरैनास्थले भाजपेति दलस्य प्रत्याशी समर्थने जनमतं निवेदयेत्। तत्रैव सः उत्तरप्रदेशस्य आगरा बरेली शाहजहांपुर इति 3 जनपदेषु निर्वाचनसभाः सम्बोधयेत्। तावत् लोकसभा निर्वाचनस्य चतुर्थचरणार्थं नामाङ्कनपत्रप्रपूरणस्य अद्य अन्तिमं दिनम् अस्ति। एतस्मिन् चरणे 9 राज्येषु अथ एकस्मिन् केन्द्रशासिते प्रदेशे व्यापृतेषु 96 आसनेषु मतदानं भविष्यति। चतुर्थे चरणे एतस्मिन् आन्ध्रप्रदेशस्य 25 आसनेषु, तेलंगानाराज्यस्य 17 आसनेषु, उत्तरप्रदेशस्य 13 आसनेषु, महाराष्ट्रस्य 11 आसनेषु, मध्यप्रदेश पश्चिमबंगालयोः पृथक् पृथक् 8 आसनेषु, बिहारराज्यस्य 5 आसनेषु, झारखंड ओडिशा इत्येतयोः राज्ययोः पृथक् पृथक् 4 आसनेषु अथ जम्मूकश्मीरस्य 1 आसने च मतदानानि आयोजयिष्यन्ते। तावत् नामाङ्कनपत्राणाम् अन्वीक्षणं श्वः विधास्यते। एतस्मिन् चरणे मतदानं तु मे मासस्य 13 दिनाङ्के अनुष्ठास्यते। केन्द्रीय गृहमंत्री अथ भाजपेति दलस्य वरिष्ठ प्रचारकः अमित शाहः अद्य तेलंगाना ओडिशा इति राज्यद्वये निर्वाचनप्रचारं कुर्यात्। तदीया प्रथमा निर्वाचनपरा जनसभा तेलंगाना राज्यस्य मेडक इति संसदीये क्षेत्रे आयोजिता स्यात्। मेडक इति लोकसभासनं तेलंगाना राज्यस्य 17 लोकसभासनेषु एकं महत्त्वपूर्णमासनमस्ति। एतदनन्तरम् अमित शाहः ओडिशा राज्यस्य बालांगीर संसदीय क्षेत्रस्य अन्तर्गतम् ओडिशा राज्यस्य सोनपुरनगरे जनसभां सम्बोधयेत्। ध्येयास्पदमेतत् यत् ओडिशा राज्ये लोकसभा विधानसभा इति निर्वाचनद्वयमपि सहैव 4 चरणेषु आयोजयिष्यते। अत्रैव क्रमे शासनाधिरूढस्य दलस्य अध्यक्षः अथ ओडिशा राज्यस्य मुख्यमंत्री नवीन पटनायकः अपि स्वीये गृहक्षेत्रे हिंजिली इत्यत्र प्रचारं कृतवान्। ओडिशा राज्यस्य विकासाय संकल्पं गृहीतवान् अथ बीजेडी इति दलाय ऐतिहासिकं 6ठ वारं कार्यकालम् अभियाचितवान्।
सैम पित्रोदा इत्यस्य रिक्थरूपकरविषये प्रचारं गतस्य तस्य वक्तव्यस्य गृहमन्त्री अमितशाहः भर्त्सनां कृतवान्। असौ उक्तवान् यत् कांग्रेसदलं सैम पित्रोदा इत्यस्य वक्तव्यस्य अनन्तरं पूर्णतः स्ववास्तविके रूपे समक्षम् आयातमस्ति। तेन उक्तं यत् प्रधानमन्त्री नरेन्द्रमोदी यदा एतस्मिन् विषये उक्तवान् तदा राहुल गान्धिः, सोनिया गान्धिः अथ च सम्पूर्णं कांग्रेसदलमपि पृष्ठे आगच्छन्। यत् दलस्य एतत् उद्देश्यं नास्ति इति परं सैम पित्रोदा इत्यस्य वक्तव्येन एतेषाम् उद्देश्यं पूर्णतः स्पष्टम् अभवत्। इंडियन ओवरसीज कांग्रेस इत्यस्य अध्यक्षः सैम पित्रोदा इत्यस्य रिक्थकरम् आलक्ष्य वक्तव्यमधुना चर्चापथे नूतनप्रकरणरूपमिव जातमस्ति। वस्तुतः सैम पित्रोदा इत्यसौ उक्तवान् आसीत् यत् संयुक्तराज्य अमेरिकादेशे यथा रिक्थकरः भारते अपि तथाविधः न्यायः नास्ति इति। तेन उक्तं यत् एतस्मिन् विषये अपि चर्चा भवेत्। सैम पित्रोदा इत्येषः संयुक्तराज्य अमेरिकादेशस्य रिक्थकरप्रणालीं भारते स्थापयितुं परामृष्टवान्। एतदन्तर्गतं जनस्य मृत्योः परं तस्य सम्पत्तेः प्रतिशतं 55% भागः प्रशासनम् अधिकुरुते। Tax. So if, let's say, one has $100 million worth of wealth, and when he dies, he can only transfer probably 45% to his children. 55% is grabbed by government. Now that's an interesting law. It says, you in your generation made wealth, you are leaving now, you must leave your wealth for public. Not all of it, half of it. Which to me sounds fair. In India, you don't have that. If somebody is worth 10 billion and he dies, his children get 10 billion. Public get nothing. And law says, you get half of it, public gets half of it. So these are the kind of issues people will have to debate, discuss. I don't know what the conclusion would be at the end of the day. But when we talk about redistributing wealth, we are talking about new policies, new programs that are in the interest of the people and not in the interest of super rich only. कन्नौजतः नामाङ्कनविषये समाजवादी पार्टी इति दलस्य प्रमुखः अखिलेश यादवः उक्तवान् यत् यदा नामाङ्कनं भविष्यति तदा स्वयमेव एतत् सम्बद्धं ज्ञानं सर्वसमक्षं भविष्यति इति। इण्डी इति महासंयुतेः जयं दृढतया वर्णयन् सः उक्तवान् यत् प्रश्नः कन्नौजस्य ऐतिहासिकविजयस्य अस्ति। एतस्मिन् निर्वाचने तु भाजपादलं नूनम् इतिहासत्वम् आप्नुयात् इत्यपि तदीयं वक्तव्यम्। जब नॉमिनेशन होगा तो आपको खुद पता लग जाएगा और हो सकता है नॉमिनेशन से पहले ही आपकी जानकारी होगी। कन्नौज का ऐतिहासिक जीत का है। कन्नौज अलग बात है, लेकिन उससे ज्यादा जो जनता ने मन बनाया है, इंडिया गठबंधन भविष्य से बन के आ रहा है और भारतीय जनता पार्टी इतिहास बन जाएगी इस चुनाव में। कांग्रेस दलस्य घोषणापत्रम् आलक्ष्य भारतीय जनता पार्टी इति दलम् अनारतं कठोर वक्तव्यं प्रकाशयत् अस्ति। भाजपादलीयाः कार्यकर्तारः अकबर मार्गे ह्यः विरोधप्रदर्शनमपि कृतवन्तः। एतस्मिन् अवसरे दिल्लीप्रदेशस्य भाजपादलाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ कांग्रेसदलं पृष्टवान् यत् अपि देशे अस्मिन् सनातनधर्मित्वम् अपराधः अस्ति। कांग्रेसदलम् एतस्य धर्मस्य अनुयायिनां मङ्गलसूत्राणि आभूषणानि च कस्मै दातुमिच्छति। राहुल गान्धिः एव प्रश्नस्य एतस्य दद्यात् उत्तरम् इति। कांग्रेस का जो मैनिफेस्टो में स्त्री धर्म पर जो हमला है, ये सीधा सीधा देश के बहुसंख्यक समाज पर हमला है। इस देश में तुष्टीकरण की नीति को बढ़ाने का हमला है, इस देश को कमजोर करने की कोशिश है। मैं कांग्रेस से एक सवाल पूछना चाहता हूँ। आपने घोषणा पत्र में लिखा है कि हम सत्ता में आएंगे तो आर्थिक सर्वेक्षण कराएंगे, संपत्ति का सर्वे करवाएंगे। वो संपत्ति किसे बांटना चाहते हैं? आपके प्रधानमंत्री मनमोहन सिंह बोलकर गए कि इस देश की संपदा पर पहला अधिकार मुसलमानों का है। तो ये जो बहनें खड़ी हैं, क्या हिंदू होना गुनाह है क्या? इस सैम पित्रोदा का भी बयान आया जिन्होंने इनहेरिटेंस लॉ का जिक्र किया है। इनके घोषणा पत्र में जो लिखा गया है, ये बड़ी गहरी साजिश है जो उस सोच को पुष्टा करती है कि कैसे हिंदुओं के खिलाफ ये लोग काम कर रहे हैं। आज हम यहाँ से चल के कांग्रेस के दफ्तर में जाएंगे और उनकी इस सोच का विरोध करेंगे। प्रधानमंत्री नरेन्द्र मोदी दिल्ल्याः भारतमण्डपम् इत्यत्र आयोजितम् आपदा प्रतिरोधि संरचनापरम् ऐषमः अन्ताराष्ट्रिय सम्मेलनं
सम्बोधितवान्। एतस्मिन् अवसरे प्रधानमन्त्रिणा उक्तं यत् गतेषु वर्षेषु आपदा प्रतिरोधि संरचनपरा वृद्धिः प्रभावशालिनी सिद्ध्यति या शुभं भविष्यं प्रति सूचयति इति। In the last few years, the growth of the Coalition for Disaster Resilient Infrastructure has been impressive. We have come a long way since 2019 when CDRI was launched. It is now a global coalition of 39 countries and 7 organizations. This is a good sign for the future. प्रधानमंत्री अत्र एतदपि उक्तवान् यत् प्राकृतिक्यः आपदाः निरन्तरं गम्भीराः जायमानाः इव आलक्ष्यन्ते इति वयं सर्वे अनुभवामः। प्रधानमन्त्रिणा निगदितं यत् सम्यक् भविष्यार्थं साम्प्रतम् अस्माभिः नमनीयासु आधारभूतसंरचनासु निवेशः करणीयः येन आपदायाः अनन्तरं स्वाभाविकतया साहाय्योद्धार पुनर्वासादीनां च विषये अधिकम् अवधानं समेषां स्यात् इति। राष्ट्रपति पदासीना द्रौपदी मुर्मु देहरादूनस्थायाः इंदिरा गांधी राष्ट्रीय वन अकादम्याः दीक्षांत समारोहे भारतीय वन सेवायाः प्रशिक्षुवर्गम् उद्दिश्य सम्बोधनं विहितवती। स्वकीय सम्बोधनक्रमे सा निरूपितवती यत् वयं तथ्यमेतत् दिनानुदिनं विस्मरामः यत् वनानि इव अस्मभ्यं जीवनकारकाणि इति। राष्ट्रपति पदासीनया द्रौपदी मुर्मु वर्यया अत्र सर्वे प्रशिक्षवः अधिकारिणः प्रबोधिताः यत् वन संरक्षणस्य प्रशासनपरं दायित्वं महनीयं भवतामेव अथ भवन्तः स्वकीयोत्तरदायित्वजातस्य विशेषतः निर्वहणं विधास्यन्ति इति मदीया अस्ति आशा इति। राष्ट्रपति पदासीना द्रौपदी मुर्मु महिला वन पदाधिकारिवृन्दमपि विशेषतः अत्र प्रशंसन्ति। उक्तवती यत् निकटवर्तिकाले महिला वनाधिकारिवृन्दस्य संख्या इतोपि वर्धेत इति अहम् आशासे। IPL इत्येतस्यां प्रथित क्रिकेट प्रतियोगितायां गतदिने क्रीडिते द्वन्द्वे डेल्ही कैपिटल्स इति दलेन गुजरात टाइटन्स इत्येतत् दलं 4 धावनाङ्कैः पराभूतम्। तावत् अद्य एतस्यां प्रथित क्रिकेट प्रतियोगितायां हैदराबाद बेंगलुरु दलयोः मध्ये संघट्टः भवेत्। ध्येयास्पदम् एतत् यत् सनराइजर्स हैदराबाद दलम् अंकतालिकायां तृतीये स्थाने राजते, तत्रैव RCB इत्येतत् दलं तु अन्तिमे स्थाने एव। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।